तस्य श्रीराहुमन्त्रस्य ब्रह्मा ऋषिः पङ्क्तिछन्दः राहुदेवता रामबीजं देशः शक्तिः श्रीराहुप्रीत्यर्थे जपे विनियोगाः। वन्दे राहुं धूम्रवर्ण अर्धकायं कृताञ्जलिं विकृतास्यं रक्तनेत्रं धूम्रालङ्कारमन्वहम्। ॐ शिरोरूपाय विद्महे अमृतेशाय धीमहि तन्नो राहुः प्रचोदयात्। ॐ रां राहवे नमः। ॐ भ्रां भ्रीं भ्रौं सः राहवे नमः। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वर्भानुर्भानुभीतिरः ग्रहराजसुधापायी राकातिथ्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः सैहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्टो रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महति पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं सततं पठते यस्तु जीवेद्वर्षशतं नरः। ॐ राहवे नमः। ॐ राहवे नमः। ॐ राहवे नमः।